श्रीकृष्णवरदाष्टकं परमानन्दसर्वस्वं पाशुपाल्यपरिष्कृतं चिरमास्वादयन्ती मे जृम्यतां चेतस्थितिः। दूरदौरमुपारुह्य पततामपि चान्तरा सकृदाक्रन्दनेनैव वरदः करदो भवेत्। मम चेतसि माद्यतो मुरारेः मधुरस्मेरमुपाध्वमाननेन्दुं कमनीयतनोः कटाक्षलक्ष्मीं कन्यापि प्रणतेनु कामधेनोः वरदस्य वयं कटाक्षलक्ष्मीं वरयामः परमेण चापलेन। सुकृदप्युपगम्य सम्मुखं सहसा वर्षति योषितोऽपि कामं जुम्रतां वो हृदये जगत्त्रयी सुन्दराः कटाक्षभराः अम्बोदान् गगनचरान्नाह्यमानस्य बालस्य जुम्रन्ताम्बः करिगिरिजुषः कटाक्षच्छटा विभोर्मनसि अम्बोदरमदः कृत्वा हशान् स्वरं शयानस्य वज्रजनवनिता मदान्तकेली कलहकटाक्षावलक्षविभ्रमो वः विहरतु हृदये विलाससिन्धुर्मुहरबिलिङ्गितमुग्धशैशवश्रीः वरवितरणकेलिधन्यधन्या मधुरतराः करुणाकटाक्षलक्ष्म्याः करिगिरिसुकृताङ्कुरस्य कस्या विनववारिवहस्य बिभ्रताम्बः इत्यष्टकं पुष्टरसानुबन्धं विनोदगोष्ठीसमये वियुङ्क्त्मां वज्राङ्गनानां कुचयोः करीन्द्र शैलस्य मौलो च मुहुर्विहर्ता श्रीकृष्णलीला शुकवाग्मीभिरेवं विदाभिर्विदुदाहताभिः पुष्णन्तु धन्याः पुनरुक्तहर्ष मायुंषि पीयूष तरङ्गिणीभिः इति कृष्णलीलाशुकमहाकविमुनिविरचितं श्रीकृष्णवरदाष्टकं सम्पूर्णम्।